अद्रोहः सर्वभूतेषु कर्मणा मनसा गिरा अनुग्रहश्च दानञ्च शीलमेतत् प्रशस्यते। अयि विद्याशीलाः संस्कारसम्पन्नाः च वार्तावली वीक्षकाः वार्तावल्याः अभिनवे विशिष्टे च एतस्मिन् अंके तत्र भवतां सर्वेषामपि प्रणाममुद्रया स्वागतं कुर्वन् अहमेषः अत्र उपस्थितः नारायणदत्तमिश्रः। अहं गवीशद्विवेदी अपि कार्यक्रमारम्भे सर्वेभ्यः पुरस्करोमि। नमो वाकम्। स्वागताभिनन्दनक्रमे सर्वादौ प्रस्तुमः एतदङ्कीयं धर्मपरायणता प्रबोधकं सुभाषितम्। सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः सुखं च न विना धर्मात् तस्मात् धर्मपरो भवेत्। सभी प्राणियों की सभी प्रवृत्तियां सुख के लिए होती हैं और वह सुख बिना धर्म के नहीं प्राप्त होता है। अतः सभी प्राणियों को सदैव धर्म का पालन करना चाहिए। The natural tendency of humans is to attain happiness, which is not possible without adhering to dharma. Therefore, everyone should consistently uphold the principles of dharma. शिक्षाप्रदं नूनम् अद्यतनं सुभाषितम्। सत्यं यदि मनः सुखकरम् आह्लादितं प्रसन्नतया वा संभृतं करणीयं तर्हि जीवने धर्माचरणं तु अनिवार्यमेव। सत्यम्। अनेन जीवनप्रवाहः अपि सम्यक् भवति। अथ जीवनगतं प्रवाहं प्राप्तुं तु वयं सर्वे भवामः कृतप्रयत्नाः क्रियमाणप्रयत्नाः वा। अतः तमेव प्रवाहं समीपतः अधिगन्तुं वार्तागतप्रवाहप्रभावेण भवामः वयं सम्प्रति संयुताः। माइक्रोसॉफ्ट इत्यस्य सञ्चिका वितरकस्य विफलतायाः कारणात् विमानसेवा सहिताः बह्व्यः सेवाः सकले अपि जगति कुप्रभाविताः जाताः। माइक्रोसॉफ्ट इत्येतस्याः संस्थायाः क्लाउड इत्याख्यसेवानां निष्क्रियतावशात् एषा समस्या उत्पन्ना जाता आसीत्, परं स्थितिः साम्प्रतं सामान्यी भवति। प्रधानमंत्री नरेंद्र मोदी एक्स इत्याख्ये सामाजिकान्तर्जालपटले मासिककार्यक्रमेण मन की बात इत्येतेन सम्बद्धां सूचनां संविभाजितवान्। प्रधानमन्त्रिणा एतन्मासान्ते प्रसारयिष्यमाणम् अङ्कम् आलक्ष्य बहुप्रतिस्पन्दनावाप्त्या हर्षः प्रकटितः। अथ माइगोव नमो ऐप् इत्यत्र स्वकथ्यानि संविभाजयितुं जनाः प्रेरिताः अपि। त्रयाणाम् अपराधसम्बद्धविधीनां समीक्षायै 7 सदस्यान्वितायाः विशेषसमितेः घटनाय पश्चिमबङ्गालप्रशासनस्य निर्णयस्य निन्दा जायते, यतः संविधाने लोकसभया राज्यसभया अभ्युपगतानां विधीनां समीक्षायाः किमपि प्रावधानं नास्ति। संयुक्त राष्ट्र सुरक्षा परिषदि आतंकवाद विरुद्धम् आर्थिक साहाय्यं समेत्य सर्वसमर्थनं प्रदातुं भारतेन आह्वानं कृतम् अस्ति। तत्र भारतीय राजदूतः आर् रवीन्द्रः एतस्मिन् विषये क्षेत्रीयोपक्षेत्रीय संघटनानां महत्त्वपूर्ण भूमिका स्यात् इत्यपि सबलं प्रोक्तवान्। बांग्लादेशे वृत्तिक्षेत्रीयम् आरक्षण विषयम् अवलम्ब्य देशव्यापी जनसञ्चरणरोधः जातः अस्ति। तत्रत्या तावत् सर्वतः नेतृत्वं निभालयन्ती प्रतीयते। तत्र वृत्तिपरम् आरक्षण विषयं विरुध्य जातायां हिंसायां शताधिकजनाः मृत्युमुपगताः। एतन्मध्ये प्रायः 400 भारतीय छात्राः स्वदेशं प्रत्यावर्तिताः सन्ति। संयुक्त राज्यामेरिकादेशे आगामी राष्ट्रपति निर्वाचनार्थं डोनाल्ड ट्रम्प इत्यसौ राष्ट्रपतिपदाय प्रत्याशित्वं स्वीकृतवान्। प्रत्याशित्व स्वीकृतेः पश्चात् रिपब्लिकन् नेशनल कन्वेन्शन इत्याख्ये राष्ट्रीय सम्मेलने ट्रम्प इत्यसौ उक्तवान् यत् अहं केवलं संयुक्त राज्यामेरिकादेशस्य अर्धभागाय न अपितु महतः सम्पूर्णदेशस्य कृते संघर्षं करोमि इति। बीसीसीआई इत्येतेन भारतीय क्रिकेट मण्डलेन आगामिन्यै श्रीलंका यात्रायै एकदिवसीयस्य T20 इत्यस्य च क्रीडाप्रारूपार्थं भारतीयदलयोः घोषणा कृता। एकदिवसीय क्रीडायां रोहित शर्मा सूर्यकुमार यादवः च 20-20 क्रीडायां दलस्य नायकत्वं भजेते। भारतीय ज्ञान परंपरा संपोषकेषु विश्वविद्यालयेषु प्राचीनतरे अन्यतमे च कलकत्ता विश्वविद्यालये अनतिचिरमेव पंडित प्रेमचंद्र तर्कवागीश व्याख्यानपरः कार्यक्रमः आयोजितः जातः। कार्यक्रमे एतस्मिन् सारस्वतातिथिरूपेण उपस्थितस्य श्रीविद्याशीर्षतीर्थस्वामिनः सम्माननं स्वामी विवेकानंद पदकप्रदानेन समं जातम्।
प्रवाहि वार्तानाम् अनन्तरम् अधुना केन्द्रज प्रभागे समयः अस्ति वृत्तप्रस्तुतेः। वृत्तं च एतस्मिन् पर्याये अस्ति संस्काराधृतं। दर्शकाः जानन्ति एव भवन्तः यत् भारतीयज्ञानपरम्परायां जन्मतः मृत्युं यावत् 16 संस्काराः वर्णिताः सन्ति। आम्, किमस्ति एतेषां संस्काराणां वैशिष्ट्यम् अथ किं च अस्ति प्रयोजनम् इति अवलोकयामः एतेन वृत्तविशेषेण। संस्कृतेनैव संस्काराः, संस्कारैरेव संस्कृतिः, संस्कृत्यैव भुवि ख्यातं राष्ट्रमार्यं नु भारतम्। संस्कृतेन संस्काराः, संस्कारैः संस्कृतिः, अथ संस्कृत्या एव अस्ति अस्तित्वं भारतस्य। आध्यात्मिकताश्रिता वैदिकी भारतीया संस्कृतिः ऋषिमुनिभिः ख्यापितैः विज्ञानसम्मत प्रक्रियापरैः संस्कारैः एव अस्ति परिप्लाविता। संस्कारो नाम संस्करणं, परिष्करणं, विमलीकरणं, विशुद्धीकरणम् इति। शरीरात्मनोः पवित्रतायै अथ सामाजिक धर्म संभरिताय जीवनाय मानवेषु अपेक्षितानां गुणानां विकासः, सद्गुणस्थापना प्रयत्नः एव भवति वैदिक विचारधारायां संस्कारः। तावत् शरीरात्मनोः शुद्ध्यर्थं गर्भाधानतः अन्त्येष्टिपर्यन्तं क्रियमाणाः 16 विधाः भवन्ति संस्काराः। एतेषु 16 संस्कारेषु उत्तमसन्ततेः निर्माणार्थं शिशोः जन्मपूर्वं मन्त्रोच्चारपुरस्सरं गर्भाधान, पुंसवन, सीमन्तोन्नयनेति 3 संस्काराः क्रियन्ते। शिशोः जन्मपश्चात् 13 संस्कारेषु प्रथमः जातकर्म संस्कारः भवति। जन्मनः पश्चात् 11 दिने नामकरण संस्कारः, अथ 4 मासे शिशोः निष्क्रमण संस्कारः अर्थात् बहिः गमन संस्कारः विधीयन्ते। जन्मनः 6 मासे अन्नप्राशन संस्कारः विधीयते। बालकस्य बुद्धिविकासार्थं केशच्छेदनमिति चूडाकर्म संस्कारः अपि भवति। ततः परं स्मरणशक्तिसंवर्धन द्योतकः कर्णवेध संस्कारः समाचर्यते। गुरोः समीपमुपेत्य द्विजार्थं महत्वपूर्णः 10मः उपनयन संस्कारः विधीयते। ततः अनन्तरं वेदारम्भ संस्कारेण सममेव समारभते बालकस्य औपचारिकी वैदिकी शिक्षा। औपचारिकं विद्याध्ययनानन्तरं पुनः गृहगमनमेव उच्यते समावर्तन संस्कारः। ततः परं क्रियते पुरुषार्थचतुष्टिसाधकः विवाह संस्कारः। गृहस्थाश्रमस्य सकलविधं दायित्वं प्रपूर्य योगाभ्यासार्थं, शास्त्रविचारणार्थं, महात्मनां संगार्थं वानप्रस्थसन्न्यासेति संस्कारद्वयं विधीयेते। शरीरान्ते तावत् अन्तिमः 16 संस्कारः अन्त्येष्टि संस्कारः क्रियते। भस्मान्तं शरीरं ऋतुदानेन समारब्धस्य देहस्य कर्मावसानम्। शरीरस्य अन्ते तावत् 16 अन्तिमः च संस्कारः अन्त्येष्टि संस्कारः क्रियते। अर्थात् भस्मान्तं शरीरं ऋतुदानेन समारब्धस्य देहस्य कर्मावसानम्। भारतीय धर्मग्रन्थेषु प्रोक्ताः सर्वेऽपि एते वेदोक्ताः 16 संस्काराः मानवजीवनस्य सकलमपि लक्ष्यं सम्प्रापयन्ति इति सिद्धमेव। शोभनं वृत्तं वृत्तप्रस्तुतेः अनन्तरम् अधुना कालक्रमः प्रवर्धयति अस्मान् त्रिज्याप्रभागान्तरवर्ति साक्षात्कारप्रसारणं प्रति। अद्य च एतस्मै साक्षात्कारप्रसारणाय साधितसम्पर्कः विशिष्टः जनः अस्ति संस्कृतसंवर्धनयोजनानिरीक्षकः संस्कृताचार्यः।
एषः अतिथिः अस्ति दिल्लीस्थस्य केन्द्रीयसंस्कृतविश्वविद्यालयस्य आचार्यः प्रोफेसर् मधुकेश्वर भट्टः। आयान्तु महोदयेन सह दृश्याङ्कितं संवादम् एतम् अवलोकयामः। प्रिय वीक्षकाः, अद्य अस्माभिः साकं साक्षात्काराय उपस्थितः अस्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य आचार्यः अथ केन्द्रीय योजनानां निदेशकः प्रोफेसर् मधुकेश्वर भट्टवर्यः। महोदय, वार्तावली कार्यक्रमे भवतां हार्दं स्वागतं व्याहरामि। भवतः अपि धन्यवादं विज्ञापयामि महोदय। आचार्यवर्य, सर्वादौ पृष्टुम् इच्छामि यत् भवान् केन्द्रीय संस्कृत विश्वविद्यालये अनेकेषु पदेषु कार्यं कुर्वन् अस्ति। तत्रापि संस्कृत संवर्धन योजनानां भवान् निदेशकत्वमपि निभालयति। एतासां योजनानां वैशिष्ट्यं किमस्ति? महोदय, केन्द्रीय विश्वविद्यालयेन सञ्चाल्यमानाः इमाः योजनाः वस्तुतः भारतसर्वकारस्य मन्त्रालयेन सञ्चाल्यमानाः इमाः योजनाः सन्ति। केन्द्रीय संस्कृत विश्वविद्यालयः नोडल एजेन्सी रूपेण कार्यं करोति। प्रायः 13 संस्कृत संवर्धन योजनाः अत्र अन्तर्भवन्ति। तत्र प्रमुखाः वर्तन्ते संस्कृत अध्येतॄणां कृते छात्रवृत्तिप्रदानं प्रमुखम्, एवमेव संस्कृतविद्यालयेषु महाविद्यालयेषु ये कार्यं कुर्वन्ति अध्यापकाः तेषां कृतेपि अनुदानराशिः अनया योजनया अत्र दीयते। एवमेव शास्त्रचूडामणिः इति काचित् योजना वर्तते। ये विद्वांसः वर्तन्ते स्वगृहे अथवा महाविद्यालये ये कार्यं कुर्वन्ति, शास्त्रेषु परिश्रमं कुर्वन्ति ये विद्वांसः, तेषां कृते शास्त्रचूडामणिः इति काचित् योजना परिकल्पिता वर्तते। एवमेव 13 योजनाः अत्र वर्तन्ते। छात्रवृत्तिविषये मया अत्र उल्लेखः कृतः। प्रायः 9मकक्षातः विद्यावारिधिकक्षां यावत् अस्माभिः अत्र छात्रवृत्तिः प्रदीयते। इमे अंशाः अत्र मुख्याः सन्ति। केन्द्रीय योजनायां शास्त्राणां भारतीयज्ञानपरम्परा सम्बद्धानां विषयाणाम् अध्ययनाय कीदृशी अत्र योजना अस्ति? कृपया विज्ञापयतु। अत्र अस्माभिः काचित् योजना परिकल्पिता वर्तते। 18 परियोजना इति वर्तते। भारतसर्वकारस्य शिक्षामन्त्रालयेन इयं सञ्चाल्यमाना योजना। अत्र 18 विभागाः वर्तन्ते। यथा योजनारूपेण अस्माभिः यथा ग्रन्थानां पुनः प्रकाशनम्, अपि च भारतीयज्ञानपरम्परायां विद्यमानानाम् अनेकेषां ग्रन्थानां पुनः प्रकाशनम् अपि भविष्यति। एवमेव सहस्रशः पाण्डुलिपयः वर्तन्ते, तेषामपि प्रकाशनार्थम् अत्र अस्माभिः अनुदानराशिः अनया योजनया परिदीयते। एवमेव 18 योजनाः अत्र वर्तन्ते। एवं संस्कृतस्य प्रचारार्थम् अत्र आवासीयप्रशिक्षणार्थमपि अस्माभिः धनराशिः अत्र प्रदीयते। एवं रूपेण 18 परियोजनामाध्यमेन संस्कृतस्य प्रचारः अपि च भारतीयज्ञानपरम्परायाः प्रचारश्च अनेन माध्यमेन अस्माभिः क्रियते। आचार्यवर्य, यदि आधुनिकविषयान् चर्चयामः चेत् केन्द्रीयसंस्कृतविश्वविद्यालये के विषयाः सन्ति ये पाठ्यक्रमे योजिताः, एवं च येन संस्कृतेतरजनाः अपि अनेन सम्पृक्ताः भवेयुः? भारतीयं विधिशास्त्रमधिकृत्य छात्राः जानीयुः, अपि च न केवलं प्राचीनविधिशास्त्रम् अपि च आधुनिकपद्धत्या प्राचीनविधिशास्त्रं ते पठेयुः, छात्राः अधिगच्छेयुः इति कारणेन अस्माकं माननीयकुलपतिभिः अयं नूतनः पाठ्यक्रमः अस्माभिः विश्वविद्यालयेन आरब्धः वर्तते। अधुना प्रवेशारम्भः जातः केन्द्रीयसंस्कृतविश्वविद्यालयस्य जयपुरपरिसरे। न केवलं तत्र अयं पाठ्यक्रमः, अपि च प्राशासनिकक्षेत्रेषु अपि संस्कृतज्ञाः संस्कृतछात्राः प्रविशेयुः इति धिया अस्माभिः इदानीं लखनौ परिसरे अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य लखनौ परिसरे
एडमिनिस्ट्रेटिव् विषये UPSC परीक्षासु ये छात्राः भागं ग्रहीतुम् इच्छन्ति सज्जतायै तेषां कृते अयं पाठ्यक्रमः नूतनपाठ्यक्रमः अत्र अस्माभिः केन्द्रीयविश्वविद्यालयेन आरब्धः वर्तते, येन न केवलं अध्यापनक्षेत्रे संस्कृतछात्राः प्रविशेयुः, अपि च प्राशासनिकक्षेत्रेपि संस्कृतछात्राः प्रविशेयुः, एवमेव विधिक्षेत्रेपि संस्कृतछात्राः प्रविशेयुः इति धिया इमे पाठ्यक्रमाः नूतनतया आरब्धाः वर्तन्ते। महोदय, प्रायः संस्कृतविश्वविद्यालयेषु संस्कृतभाषायामेव पाठ्यक्रमः निर्मितः वर्तते, तर्हि किं जनानां सुखबोधाय किं सरलमानकसंस्कृतस्य अत्र प्रयोगः कृतः वा? सत्यं कृतं विद्यते। इदानीम् अस्माकं विश्वविद्यालये एव आधुनिकविषयाः ये वर्तन्ते, अर्थशास्त्रम् अपि च सङ्गणकविज्ञानम्, एते विषयाः एवमेव भारतीयाः भाषाः वर्तन्ते, यथा इदानीं कश्चन उडिया भाषां यः जानाति कश्चन छात्रः, सः उडिया भाषया एव तत्पत्रं लेखितुं प्रभवति, एवमेव मलयाळभाषया अपि पत्रं लेखितुं प्रभवति। किन्तु संस्कृतशास्त्रार्थं ये निर्दिष्टानि यानि पत्राणि वर्तन्ते, तानि पत्राणि संस्कृतमाध्यमेन छात्राः लेखितुं शक्नुवन्ति। एवं भवता उक्तं सरलमानकसंस्कृतविषये, अस्माकं विश्वविद्यालये सरलमानकसंस्कृतेनैव पठनपाठनकार्यञ्च प्रवर्तते। सरलमानकसंस्कृतम् इत्युक्ते स्तरानुगुणं, यतोहि वयं यथा समाजे भिन्नभिन्नाः जनाः भवन्ति, सर्वेषां जनानां स्तरः समानः भवितुं नार्हति। तत् स्तरानुगुणं यदि पाठ्यक्रमः भवति, इदमेव सरलमानकसंस्कृतं, भिन्नतया अत्र नास्ति। तत्तत् स्तरं दृष्ट्वा, बालस्य स्तरं दृष्ट्वा, यूनः स्तरं दृष्ट्वा, एवमेव विदुषः स्तरं दृष्ट्वा यः पाठ्यक्रमः अथवा पाठनं यद् भविष्यति तदेव सरलमानकसंस्कृतम्। इत्युक्ते संस्कृतमतिरिच्य अन्यभाषासु अपि तत्र पाठनं भवति? न, अवश्यं, यतोहि इदानीम् आधुनिक सङ्गणकविज्ञानं वर्तते। आधुनिकसङ्गणकविज्ञानं क्वचित् आङ्ग्लभाषया, क्वचित् हिन्दीभाषया अपि तस्य पाठनं भविष्यत्येव। एवमेव अर्थशास्त्रं विद्यते, आङ्ग्लभाषया अपि अर्थशास्त्रस्य पाठनं, एवमेव हिन्दीभाषया अपि पाठनं भविष्यति। यतोहि भाषा अवगमने भाषा एकं साधनं वर्तते तावदेव। अतः यथा संस्कृतभाषया वयम् अवगमनं करिष्यामः, एवं भारतीयभाषाभिः अपि वयम् अवगमनं करिष्यामः। अतः न केवलं संस्कृतेन सह अन्याः भाषा अपि अत्र सम्मिलिताः वर्तन्ते, यतोहि अन्याः भाषाः अपि अस्माभिः ज्ञातव्याः वर्तन्ते। यतोहि तासु भाषासु अपि ये वैज्ञानिक अंशाः, भारतीयज्ञानपरम्परायाः ये अंशाः वर्तन्ते, तेषामपि अभिज्ञा भवेत्, अपि च तेषामपि ज्ञानम् अपेक्षितमस्ति इति कारणेन इमाः भाषाः अस्माभिः पाठ्यन्ते। किं तत्र वैदेशिकाः छात्राः अपि संस्कृतं पठनाय आगच्छन्ति वा? न, अवश्यम्। इदानीं मम अधीनैव कश्चन रूस् देशीयः कश्चन छात्रः आन्द्रे रुज़ल्को इति अत्र शोधकार्यं कुर्वन् वर्तते। व्याकरणस्य कारकविभक्तीनाम् एवमेव रूस् भाषायाः विभक्तीनां तौलनिकमध्ययनं करिष्यति। एवञ्च तत्र सः वदति, यथा संस्कृतभाषायाः विभक्तीनां यथा अत्र क्रमः वर्तते, तथैव तत्रापि अस्माभिः कश्चन नूतनः क्रमः अस्माभिः निर्मातव्यः इति नूतनक्रमः तेन निर्मितः संस्कृतमनुसृत्य, संस्कृतपाणिनीयं व्याकरणमनुसृत्य तेन रूस् भाषायाः कश्चन पाठ्यक्रमः, व्याकरणपाठ्यक्रमः तेन निर्मितः वर्तते तौलनिक अध्ययनेन। एवं तत्रापि एवमेव संस्कृतभाषायाः चर्चा यदा भविष्यति तदा ज्ञायते संस्कृतभाषया सह रूस् भाषायाः महान् सम्बन्धः वर्तते। क्वचित् विभक्तीनां विषये वा भवतु अथवा शब्दानां विषये वा भवतु, यतोहि संस्कृतभाषा अपि च रूस् भाषा एकस्मिन्नेव वृक्षस्य अधीने भवति इति कारणेन तयोः भाषयोः साम्यं वर्तते। अतः तेन अयं शोधविषयः स्वीकृतः वर्तते। एवम् अस्माकं केन्द्रीयविश्वविद्यालयस्य रघुनाथकीर्तिपरिसरः इति वर्तते देवप्रयागे, तत्रापि बहवः वैदेशिकछात्राः पठन्ति। अस्माकं बहुषु परिसरेषु वैदेशिकछात्राः पठनार्थम् आगच्छन्ति, अध्ययनं कुर्वन्ति, अपि च एवमेव
केन्द्रीयसंस्कृतविश्वविद्यालयस्य मुक्तस्वाध्यायपीठे प्रायः 25 देशेभ्यः छात्राः अत्र अध्ययनार्थं क्वचित् आन्लैन् माध्यमेन आगच्छन्ति, एवमेव प्रवेशं स्वीकुर्वन्ति, प्रवेशम् अत्र इदानीमपि अध्ययनं कुर्वन्तः वर्तन्ते। अतः सर्वेपि आकर्षिताः वर्तन्ते, यतोहि यत्र ज्ञानं यत्र वर्तते तत्र अवश्यं सर्वे आगच्छन्ति। अतः संस्कृतभाषा, यतोहि संस्कृतभाषायाः इदं वैशिष्ट्यं वर्तते, तत्र ज्ञानं निहितम्। अतः एव ज्ञानपरम्परा इति भारतसर्वकारस्य विशिष्टा परिकल्पना वर्तते, यतोहि ज्ञानं यत्र वर्तते तत्र सर्वेपि आकर्षिताः भवन्ति। आचार्यवर्य, भवता अस्मत् कार्यक्रमाय समयः कल्पितः, तदर्थम् अहं वार्तावलीपक्षतः दूरदर्शनपरिवारपक्षतः धन्यवादान् ज्ञापयामि। नमो नमः। भवतामपि समेषां दूरदर्शनस्य कृतेपि अहं धन्यवादं प्रकटयामि, भवते अपि अहं धन्यवादं प्रकटयामि। शोभनः संवादः। संस्कृतक्षेत्रे संवर्धनपराः योजनाः नितरां वर्धन्ताम्। अभिवर्धन्ताञ्च संस्कृतोपक्रमाः संस्कृतप्रेमिणः च। दर्शकाः जानन्त्येव भवन्तः यद् अस्माभिः अधुना संस्कृतसङ्गीतनिर्झरीरूपः प्रभागक्रमः अत्र प्रस्तोष्यते। संस्कृतसङ्गीतनिर्झरीरूपे एतस्मिन् क्रमे किमस्ति विशिष्टं प्रस्तूयमानम् अस्माभिः इति ज्ञातुं पश्यन्तु, शृण्वन्तु च संस्कृतसङ्गीतनिर्झरीम् एताम्। अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरम् अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरं हृदयं मधुरं गमनं मधुरं मधुराधिपते रखिलं मधुरं मधुराधिपते रखिलं मधुरम्। वचनं मधुरं चरितं मधुरं वसनं मधुरं फलितं मधुरं चलितं मधुरं प्रमितं मधुरं मधुराधिपते रखिलं मधुरं मधुराधिपते रखिलं मधुरम्। मधुरं संस्कृतसंभृतं सङ्गीतनिष्ठं च उपस्थापनम् एतत्। आम्, परम् अधुना इतोपि श्रोतुं श्रावयितुं वा नास्ति समयः अस्मत्पार्श्वे। भवतु, अग्रिमे अभिनवे च अङ्के बहु किमपि संस्कृतमयम् उपस्थापयितुं प्रयतामहे तावत्। तर्हि दर्शकाः, एतस्य अङ्कस्य समापनाय अधुना आदिशन्तु, भवदीयाः प्रतिक्रियाः च सततं प्रेषयन्तु। तावत् संस्कृतं च सर्वं सन्दिशन्तु इति विभावयन्तः स्तुमः सर्वान् नुमश्च सकलान् प्रियान् वार्तावली प्रेक्षकान्। गृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवार चलन्मीनावलोचना नवचम्पकपुष्पा